अथ पञ्चमोऽध्यायः सूत उवाच अथ त्वं सुखमासीन उपासीनं बृहच्छ्रवः देवर्षिः प्राह विप्रषिं वीणापाणिः स्वयन्निव नारद उवाच पारासर्य महाभाग भवतः कच्चिदात्मना परितुष्यति शारीर आत्मा मानस एव वा जिज्ञासितं सुसंपन्नमपि ते महद्भुतं कृतवान् भारतं यस्तं सर्वार्थ परिब्रह्मितं जिज्ञासितमधीतं च यत्यद् ब्रह्म सनातनम् अथापि सोच्य सात्मान मकृतार्थ इव प्रभो व्यास उवाच अस्तेव मे सरमिदं तयोक्तं तथापि नात्मा परितुष्यते मे तन्मूलमव्यक्तमगाधबोधं पृच्छामहे त्वात्मभवात्मभूतं स वै भवान् वेद समस्तगुह्य मुपासितो यत् पुरुषः पुराणः परावरेशो मनसैव विश्वं सृजत्यवत्यति गुणैरसङ्गः त्वं पर्यटन्नर्क इव त्रिलोकी मन्तश्चरो वायुरिवात्मसाक्षी परावरे ब्रह्मणि धर्मतो व्रतेहि स्नातस्य मे नूनमलं विचक्ष्वः श्रीनारद उवाच भवतानुदितप्रायं यशो भगवतो मलं येनैवासो न तुष्येत मन्यो तद्दर्शनं खिलं यथा धर्मदयश्चार्थ मुनिवर्यानुकीर्तितः न तथा वासुदेवस्य महिमाज्यानुवर्णितः न जद्वच्चश्चित्रपदं हरेर्यशो जगत्पवित्रं प्रगणीत कहि चेत् तद्वायसं तीर्थमुशन्ति मानसा न यत्र हंसा निरमन्त्यशिक्षया तद्वाग्विसर्गो जनताघविप्लवो यस्मिन् प्रतिश्लोकमवद्धवत्यपि नामान्यनस्तस्य यशोऽङ्कितानि यत् शृण्वन्ति गायन्ति गृह्णन्ति साधवः नैष्कर्म्यमप्योचितभाववर्जितं न शोभते ज्ञानमलं निरञ्जनं कुतः पुनः सस्वदभद्रमीश्वरे न चार्पितं कर्म यद्यप्यकारणम् अथो महाभागभवानमोघदृक् शुचिस्रवः सत्यरतो धृतव्रतः उरुक्रमस्याखिलबन्धमुक्तये समाधिनानु स्मरतद्विचेष्टितं ततोऽन्यथा किञ्चन यद्विवक्षतः पृथग् दृशस्तत्कृतरूपनामभिः न कुत्रचित् क्वापि न दुस्थति मतिर्लभेत वाताहतनौरिवास्पदं जुगुप्सितं धर्मकृतेऽनुशासतः स्वभावरक्तस्य महान् व्यतिक्रमः यद्वाक्यतो धर्म इति तरह स्थितौ न मन्यते तस्य निवारणं जनः विचक्षणे स्याहति वेदितुं विभो रणन्तपार्यस्य निवर्तितः सुखं प्रवर्तमानस्य गुणैरनात्मनस्ततो भवान् दर्शय चेष्टितं विभुः तक्तौर्न स्वधर्मं चरणाम्बुजं हरेर् भजन्न पक्कौ तपते ततो यदि यत्र क्व वा भद्रमबूदमुष्य किं को वार्थ आप्तो भजतां स्वधर्मतः तस्यैव हेतुः प्रयतेत कोविदो न लभ्यते यद्भ्रमतामुपर्यदः तल्लभ्यते दुःखवदन्यतः सुखं कालेन सर्वत्र गभीररहंसा न वै जनो जातु कथञ्चनाब्रजे मुकुन्दसेवन्यवदङ्गसंसृतिं स्मरन् मुकुन्दाङ्घ्रुपगुहनं पुनः विहातुमिच्छेन्न रसग्रहो यतः इदं हि विश्वं भगवानि वेतरो यतो जगत्स्थाननिरोधसम्भवः त
तद्वी स्वयं वेद भवांस्तथापि वै प्रादेश मात्रं भवतः प्रदर्शितं त्वमात्मनात्मनमावेज्य मोघदृक् परस्य पुंसः परमात्मनः कलाम् अजं प्रजातं जगतः शिवायतः महानुभावा भुवद्दयोधिगण्यताम् इदं हि पुंसस्तपसः सुतस्य वा शिष्वष्ट्यस्य सुक्तस्य च बुद्धिदत्तयोः अविच्युतोऽर्थो कविभिः निरूपितो यदुत्तमश्लोकगुणानुवर्णनम् अहं पुरातीत भवे भवं मुने दस्यास्तकस्याश्च न वेदवादिनां निरूपितो बालक एव जोगिनां शुश्रूषणे प्रावृसि निर्विचिक्तताम् तेमय्यप्येतखिल चापलेर्भके दान्ते धृतक्रीडनकेऽनुवर्तिनि चक्रुः कृपां यद्यपि तुल्यदर्शनः शुश्रूष्यमाणे मुनयोल्पभाषिणि उच्छिष्टलेपानुनुबोधितो द्विजेः सकृत् स्मः भुञ्जे तदपास्तकिल्विषः एवं प्रवृत्तस्य विशुद्धचेतसः तद्धर्म एवात्मरुचिः प्रजायते तत्रान्वहं कृष्णकतः प्रगायता मनोग्रहेणा शृणवं मनोहरः तः श्रद्धया मेऽनुपदं ऋषिन्वतः प्रियश्रवस्याङ्गममाभवद्रुचिः तस्मिंस्तदा लब्धरुचिर्महामुने प्रियश्रवस्यं खलितामतिर्मम ययाहमेतत् सदसत्स्वमायया पश्ये मयि ब्रह्मणि कल्पितं परे इत्थं शरत्प्रावृसिकावृतो हरे विसृण्वतो मेऽनुसवं यशोमलं सङ्कीर्त्यमानं मुनिभिर्महात्मभिर्भक्तिः प्रवृत्त्यात्मरजस्तमोपहा तस्यैव मेऽनुरक्तस्य प्रसितस्य हतेन सह श्रद्धधानस्य बालस्य दास्तस्यानुचरस्य च ज्ञानं गुह्यतमं यत्यत् साक्षाद् भगवतोदितम् अन्वौ वोचन् गमिष्यान्तः कृपया दीनवत्सलः येनैवाहं भगवतो वासुदेवस्य वेदसः मायानुभावमविदं येन गच्छन्ति तत्पदम् एतत् संसूचितं ब्रह्मस्तापत्रयाचिकित्सितं यदीश्वरे भगवते कर्म ब्रह्मणि भावितम् आमयो यश्च भूतानां जायते येन सुब्रत तदैव्याज्यामयं द्रव्यं न पुनाति चिकित्सितम् एवं नृणां क्रियायोगः सर्वे संसृतिहेतवः त एद्वात्मा विनाशाय कल्पन्ते कल्पितः परे यदत्र क्रियते कर्म भगवत्परितोषणं ज्ञानं यत्यदधीनं हि भक्तियोगसमन्वितम् कुर्वाणायत्र कर्माणि भगवच्छिखया सकृत् गृह्णन्ति गुणमानानि कृष्णस्यानुस्मरन्ति च नमो भगवते तुभ्यं वासुदेवाय धीमहि प्रद्युन्मायानिरुद्धाय नमः सङ्कर्षणाय च इति मूर्त्याभिधानेन मन्त्रमूर्तिमूर्तिकं यजते यज्ञपुरुषं ससम्यग्दर्शनं पुमान् इमं स्वनिगमं ब्रह्मन् नव्येत्य मदुनुष्ठितम् अदान् मे ज्ञानमैश्वर्यं यस्मिन् भावं च केशवः त्वमाप्यदभूश्रुतः विश्रुतं विभो समाप्यते येन विदाम्बुभुत्सितम् अख्याहि दुःखैर्मुहुरुर्निदात्मनां संक्लेशनिर्वाणमुशन्ति नान्यथा इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे व्यास नारद संवादे पंचमोध्यायः।